దశకము 15 కపిలోపదేశము ఛందస్సు మాలిని. మతిరిహ గుణసక్తా బంధకృత్తేష్వసక్తా తు అమృతకృదు పరుంధే భక్తియోగస్తు సక్తిం మహదనుగమలభ్యా భక్తిరేవాత్ర సాధ్యా కపిలతనురితి త్వం దేవహుత్యైన్యగాదీః ప్రకృతిమహదహంకారాశ్చ మాత్రాశ్చ భూతాన్యపి హృదపి దశాక్షీ పూరుషః పంచవింశః इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यैन्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यां तद्गुणास्तं भजेरन् मदनुभजनतत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यैन्यगादीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्कं रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः मम गुणगणलीलाकर्णनैः कीर्तनाद्यैः मयि सुरसरिदोघप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यैन्यगादीः अहह बहुलहिंसा सञ्चितार्धैः कुटुम्बं प्रतिदिनमनुपुष्णन् श्रीजितो बाललाली विशतिह गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यैन्यगादीः युवतिजठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यं पुनरपि बत मुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यैन्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाध्वोपगामी मयि निहितमकामं कर्मतोधक्पदार्थं कपिलतनुरिति त्वं देवहूत्यैन्यगादीः इति सुविदितवेद्यां देवही देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरथासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्यां परमगिमुबहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढं त्वं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्वभक्तिं नारायण अखिलगुरो भगवन्नमस्ते श्रीहरये नमः।